अर्पयामि गौ मातरेभ्यो नमः। पुष्पमाल्यां निवेदयामि वस्त्रोपवस्त्रं गौ मातरेभ्यो नमो नमः। इमान् उपास्मै गायता नरः पवमानायेन्दवे अभिदेवाम् ईयक्षते गौ मातरेभ्यो नमः। इमान् गन्धादुपचारान् समर्पयामि पुष्पमाल्यां निवेदयामि। गौमात्रेभ्यो नमो नमः। भगवति मम चित्तं पादयोस्तेष्टु नित्यं ब्रह्मभुजनेगुमं दर्शने ते च मूर्त्याः प्रतिभोम भयामि केवलास्तेस्तु भक्ति शरणकमल मध्ये अस्तु नित्यं निवास यदा चरपदविष्टं मात्राहीनं च लोये तथा।